कीलक स्तोत्रम विनियोग। ओम अस्य श्री कीलक मंत्रस्य शिवऋषेः अनुष्टुभ छंद श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठांगत्वेन जपे विनियोगः। ओम नमः चंडिकायै। मार्कण्डेय उवाच विशुद्ध ज्ञान देहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः संवार्धधारिणे सर्वमेतद्विजानीया मन्त्राणामपि कीलकं सोऽपि क्षेमवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्ति उच्चाटनादीनि वास्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्धयति न मन्त्रो न औषधं तत्र न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेदमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार समवाप्नोति सुपुण्येन स तां यथा वनियन्त्रणां सोऽपि क्षेमवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामस्यां वा समाहितः ददाति प्रतिगृह्यात् गृह्णाति नान्यथैषा प्रसीदति इत्यरूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदैनान् नित्यं जपति संस्फुटं स सिद्ध स गणसोऽपि गन्धर्वो जायते नरः न चैवाप्यतटस्थस्य भयं क्वापि जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्तिरुच्यकै भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्य सम्पदः शत्रुहानि परो मोक्ष स्तूयते स न किं जनैः इति श्रीभगवत्या कीलकस्तोत्रं समाप्तम्।